षष्टिरुचोर्धर्च सयेतासां सौर्याणां श्रीसूर्य एव देवता अन्त्यमेके सूक्तमात्मनस्तवं मन्यन्ते यर्षिः सोऽहमिति ध्यातव्यं ययेतेन सौर्येण सूक्तेन श्रीसूर्यमहरहरुपतिष्ठन्ते धनधान्यबहुपुत्र निर्व्याधिवन्त आयुष्यवन्त आरोग्यवन्तोन्नाद्यवन्तो रयिवन्तो धनवन्तो बलवन्तो बहुपुत्रवन्तः श्रीकामः शान्तिकामः पुष्टिकामस्तुष्टिकामो मेधाकामः प्रज्ञाकाम आयुष्यकाम आरोग्यकामोन्नाद्यकामः एवं भास्करस्याराधनं कुर्यात् सदा गृही पापक्षयार्थी व्याधिनाशनार्थी शत्रुनाशनार्थी धनार्थी मोक्षार्थी पुत्रार्थी जीवितार्थी चिन्तितार्थी ऐश्वर्यार्थी च कुर्वीता श्रीसूर्यनारायणस्यैव सायुज्यं सरूपतां सलोकतामश्नुते पुत्री पशुमान् भवति सर्वमायुरेति नमः शौनकाय नमः शौनकाय नमः शौनकाय नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु शिवादिशः प्रदिश बुद्धिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः। ओं नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमवोषधीभ्यः नमो भाचे नमो भाचस्पताये नमो विष्णवे महते करोमि। ओं शान्तिः शान्तिः शान्तिः। सर्वं श्री संज्ञा उषाछाया पद्मिनी समेत सवितृसूर्यनारायण देवतार्पणमस्तु। स्वस्ति।